ओं श्री परमात्मने नमः अथ नवमो ध्यायः राज विद्या राज गुच्य श्री भगवानुवाचः इदं तु ते गुह्यतमं ब्रवक्ष्यामिनः ज्ञानौ विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यम् पवित्रमिदमुत्तमम् प्रत्यक्षावगमम् धर्म्यम् सुखम् कर्तुमव्ययम् अश्रद्दधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदम् सर्वम् जगदौ यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि

प्रकृति यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न मां कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते स चराचरम् हेतुनानेन कौन्तेय जगत्विपरिवर्तते अवजानन्ति मां मूढाः मनुषी तनुमाश्रितमज मम भूतमहेशर मोघाशा मोघकर्माण मोघज्ञाचेतस राक्षसीसूरी प्रकृति मोहिनी महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक् सावु पासते या ने एक्ये ने एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् आहं कृतुराहि एक्ये ह स्वधामा माउशदम् हम्ग्निहंुत पिताह जगह माता धाता पिताम वेद्यम पवित्रोकार चु रघर्ता प्रभु साक्षी निवास शरण सुहृत प्रभव प्रलयस्थान निधानं बीजमव्ययम् तपाम्यहमहौ वर्षं निगृह्णाम्युत्सृजामि च चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्या दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकौ विशालम् क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवन्त्रयि धर्ममनुप्रपन्नाः गतागतं काम कामाल भन्ते अनन्जाश्चिन्त्ययन्तो मां येजना परयुपासते तेषां नित्यअभियुक्तानां योगक्षेमं वहम यहं येप्यन्त्ये देवता भक्ताः यजन्ते श्रद्धयान्विताः कौंतेय यजन्त्य विधि पूर्वकम् अहम् हि सर्वयज्ञानाम् भोक्ता च प्रभुरेव च न तु माम् अभिजानन्ति तत्त्वेनातश्च वन्ति ते यान्ति देवव्रता देवान् पितॄन् पितृव्रताः ूतानि यान्ति धूतेत्याः यान्ति मध्याजिनोऽपि माम् पत्रम् पुष्पम् फलन्तोऽयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्वमदर्पणम् शुभाशुभफलैरेवम् मोक्ष्यसे कर्म बन्धनैः विमुक्तो मामुपैष्यसि सर्वभूतेषु न मे देशोस्ति न ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रम् भवति धर्मात्मा शाति निगच्छति प्रतिजानी न नमे भक्त प्रणश्यति मां पार्थव्यश्रि ये पिस्ु पापयोनय स्त्रिवश्यास था शूद्राः तेऽपि यान्ति परांगतिम् किं पुनर्ब्राह्मणाः पुङ्ग्याः भक्ता अनित्यमसुखलोकं अनित्यमसुखल्लोकम् इमम् प्राप्य भजस्व माम् मन्मना भवमद्भक्तः मद्याजीमान् नमस्कुरु मा मे वैष्यसि युक्तैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे राजगुह्ययोगो राज नाम नवमोऽध्यायः <laughs>